श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्कजन्मा निजमन्दरमन्दरायहीनं चरितन्ते कथयन् सुखन्निलाय समये खलु तत्र कर्दमाख्यः दृगिनच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्प्रं विलसत्केलिसरोजपाणिपद्मं हसितोलसिताननौ विभो त्वं वपुराविष्कुरुते स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुदया च देवहूत्या भवतीरितनारदोपदुष्टः समगात्कर्दममागतिप्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावादयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यकरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरान् भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वमुपादिशन् च नन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।